श्रीयंत्रोद्धारक हनुमति स्तोत्रम्। नमामि दूतम रामस्य सुखदं च सुरद्रुमम्। श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभम्। पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणम्। रामप्रियतं देवं भक्ताभीष्टप्रदायकम्। नानारत्नसमायुक्तं कुण्डलादिविराजितम्। दात्रिंसंलक्षणोपेतं स्वर्णपीठविराजितम्। 30 कोटिबीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितम्। पद्मासंस्थितं देवं षट्कोणमण्डलमध्यगम्। चतुर्भुजं महाकायं सर्ववैष्णवशेखरम्। गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिम्। हंसमन्त्रप्रवक्तारं सर्वजीवनियामकम्। प्रभञ्जन शब्दवाच्येन सर्वदुर्मतभञ्जकम्। सर्वदाभीष्टदातारं सतां वैद्रणं हवे। अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदम्। कपीनां प्राणदातारं सीतान्वेषणतत्परम्। अक्ष्यादिप्राणहन्तारं लङ्कादहनतत्परम्। लक्ष्मणप्राणदातारं सर्ववानरयूथपम्। किङ्करा सर्वदेवाद्या जानकीनाथस्य किङ्करम्। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा। तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते। नानादेशगतः सद्भक्तिः सेव्यमानं नृपोत्तमः। धूपदीपादिनैवेद्य पञ्चखाद्यस्य शक्तितः। भजामि श्रीहनुमन्तं हेमकान्ति समप्रभम्। व्यासतीर्थ यतीन्द्रेण पूजितं च विधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभयन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनम्। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम्। यन्त्रोद्धारकस्तोत्रं 16 श्लोकसंयुतम्। श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते। नमामि दूतं रामस्य सुखदं च सुरद्रुमम्। श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभम्। पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणम्। रामप्रियतं देवं भक्ताभीष्टप्रदायकम्। नानारत्नसमायुक्तं कुण्डलादिविराजितम्। दात्रिंसंलक्षणोपेतं स्वर्णपीठविराजितम्। 30 कोटिबीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितम्। पद्मासंस्थितं देवं षट्कोणमण्डलमध्यगम्। चतुर्भुजं महाकायं सर्ववैष्णवशेखरम्। गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिम्। हंसमन्त्रप्रवक्तारं सर्वजीवनियामकम्। प्रभञ्जन शब्दवाच्येन सर्वदुर्मतभञ्जकम्। सर्वदाभीष्टदातारं सतां वैद्रणं हवे। अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदम्। कपीनां प्राणदातारं सीतान्वेषणतत्परम्। अक्ष्यादिप्राणहन्तारं लङ्कादहनतत्परम्। लक्ष्मणप्राणदातारं सर्ववानरयूथपम्। किङ्करा सर्वदेवाद्या जानकीनाथस्य किङ्करम्। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा। तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते। नानादेशगतः सद्भक्तिः सेव्यमानं नृपोत्तमः। धूपदीपादिनैवेद्य पञ्चखाद्यस्य शक्तितः। भजामि श्रीहनुमन्तं हेमकान्ति समप्रभम्। व्यासतीर्थ यतीन्द्रेण पूजितं च विधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभयन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनम्। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम्। यन्त्रोद्धारकस्तोत्रं 16 श्लोकसंयुतम्।
श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं दात्रीं संलक्षणोपेतं स्वर्णपीठविराजितं 63 कोटिबीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासंस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वैद्रणं हवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्ष्यादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करा सर्वदेवाद्या जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः सद्भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्य पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्ति समप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं दात्रीं संलक्षणोपेतं स्वर्णपीठविराजितं 63 कोटिबीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासंस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वैद्रणं हवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्ष्यादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करा सर्वदेवाद्या जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः सद्भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्य पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्ति समप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं
श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं दात्रिंसंलक्षणोपेतं स्वर्णपीठविराजितं 63,00,00,000बीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासंस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वैदृढं हवे अञ्जनागर्भशम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करा सर्वदेवाद्या जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः सद्भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्य पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थ यतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं दात्रिंसंलक्षणोपेतं स्वर्णपीठविराजितं 63,00,00,000बीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासंस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वैदृढं हवे अञ्जनागर्भशम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करा सर्वदेवाद्या जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः सद्भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्य पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थ यतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं
श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते। नमामि दूतं रामस्य सुगदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं दात्रीं संलक्षणोपेतं स्वर्णपीठविराजितं 63 कोटिबीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासंस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वैदृढं हवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करा सर्वदेवाद्या जानकीनाथस्य किङ्करम् वासिनं चक्रतीर्थश्च दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः सद्भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्य पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्ति समप्रभं व्यासतीर्थ यतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते नमामि दूतं रामस्य सुगदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं दात्रीं संलक्षणोपेतं स्वर्णपीठविराजितं 63 कोटिबीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासंस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वैदृढं हवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करा सर्वदेवाद्या जानकीनाथस्य किङ्करम् वासिनं चक्रतीर्थश्च दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः सद्भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्य पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्ति समप्रभं व्यासतीर्थ यतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं
श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं दात्रीं संलक्षणोपेतं स्वर्णपीठविराजितं 63 कोटिबीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासंस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जन शब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वैद्रणं हवे अञ्जनागर्भशम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्ष्यादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करा सर्वदेवाद्या जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः सद्भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्य पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्ति समप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं दात्रीं संलक्षणोपेतं स्वर्णपीठविराजितं 63 कोटिबीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासंस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जन शब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वैद्रणं हवे अञ्जनागर्भशम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्ष्यादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करा सर्वदेवाद्या जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः सद्भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्य पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्ति समप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं
श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं दात्रिंसंलक्षणोपेतं स्वर्णपीठविराजितं 63,00,000,000बीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासंस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वैदृढं हवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करा सर्वदेवाद्या जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः सद्भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्य पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते इति श्री व्यासराजकृत यंत्रोद्धारक श्री हनुमत स्तोत्रम श्री हनुमतार्पणमस्तु। ओम हन हनुमते नमः।